विरुद्ध भोजनीयम् इति अभवत् विरुद्ध भोजनीयम् इति अभवत् इदानीं सो अस्य निवासः सः अस्य निवासः इत्यर्थे सः अस्य निवासः इत्यर्थे निवासस्थानं दर्शयितुं तथा सः अस्य निवासस्थानम् इत्यर्थे अनादि प्रत्ययः भवन्ति इति सो अस्य निवासः प्रथमान्त शब्दात् सः इति प्रथमा विभक्ति सूचकम् तत्र पश्यतु तदा आगतः वा भवतु तदधिकृत्य कृतः ग्रन्थः वा भवतु तत्र यः तच्छब्दः भवति तद् विभक्तिं दर्शयति तत्र पश्यतु सः अस्य निवासः सः अस्य निवासः इत्युक्ते अत्र प्रथमान्तशब्दं सूचयति प्रथमान्तशब्दात् इत्यर्थः सः अस्य निवासः इत्यर्थे अनादिप्रत्ययाः भवन्ति इत्यर्थः सः अस्य निवासः इत्यर्थे अस्मिन् अर्थे प्रथमान्तात् प्रत्ययः स्युः इत्यर्थः पश्यतु अस्मिन् अर्थे प्रथमान्तात् प्रत्ययः स्युः प्रथमान्तशब्दप्रत्ययः यत्र सम्प्रति उष्यते सः निवासः इति भाष्यं निवासः इत्युक्ते कः अर्थः निवासः इत्युक्ते यत्र सम्प्रति उष्यते अर्थात् इदानीं भवन्तः यत्र यत्र निवसन्ति यत्र तिष्ठन्ति यत्र यत्र निद्रादिकं करोति सः निवासः तत्र तिष्ठति सः निवासः इत्युच्यते निवासशब्दस्य कः सः अर्थः इत्युक्ते यत्र भवन्तः निवसन्ति सद्य तद् वस्तुतः निवासः इति अर्थे तस्य निवासशब्दस्य सः अर्थः यत्र सम्प्रति उष्यते सः निवासः इति भाष्ये तत्र तर्हि तत्र उदाहरणमस्ति सृग्ण एव उदाहरणमस्ति अत्रापि सृग्णः निवासः अस्य कोऽपि व्यक्तिविशेषः एक्स् ओर् वै देवदत्तः वा यज्ञदत्तः वा भवतु तस्य निवासस्थानमस्ति सृग्णदेशः तर्हि सः स्रौग्णः सः स्रौग्णः इत्युच्यते यदा वयं स्रौघ्ण यदा वयं वदामः नागपुरकर् पुणेकर् इत्यादिकं वदामः कारण सः पुणे मध्ये वसति इति कृत्वा तस्य पुणेकर् इत्युच्यते एवम् अत्र सृग्णदेशे यः वसति इति स्रौघ्णः इति यदा संस्कृते स्रौघ्णः भवति इति तत्र एवं यत्र यत्र तस्य निवासस्थानं भवति तस्मात् तस्य परिचयः भवति सृग्णः निवासः अस्य कस्यचित् कोऽपि व्यक्ति तस्य निवासस्थानमस्ति सृग्णः सृग्णदेशः तर्हि सृग्णशब्दात् अण्प्रत्ययः भवति अत्र सृग्णशब्दात् अण्प्रत्ययः सृग्णः इति रूपं भवति एवमपि अस्ति अभिजनश्च अभिजनश्च यत्र स्वयं वसति सः निवासः परन्तु यत्र पूर्वैः उषितं सः अभिजनः अर्थात् भवन्तः सर्वे इदानीं नागपुरनगरं नागपुरनगरे इदानीं भवतां नागपुरनगरं भवतां निवासः परन्तु कदाचित् भवतां पूर्विकाः अन्यस्मात् प्रदेशात् अत्र आगताः स्युः सः देशः अभिजनदेशः यत्र पूर्वैः उषितं पूर्विकाः यत्र वासं कृतवन्तः सः प्रदेशः किं भवति तस्य संस्कृते अभिजनः इत्युच्यते अभिजनः इति विवेक तर्हि निवासः भिन्नः अभिजनः भिन्नः निवासः इति यदा प्रसेण्ट् अड्रेस् अनन्तरम् अभिजनः इत्युक्ते मूलसङ्केतः यत्र यत्र भवतां पूर्विकाः आगताः सः अभिजनः इति पदद्वयं भिन्नं पदद्वयं भिन्नं भवति तत्र अभिजनार्थे अपि किं भवति अनादिप्रत्ययः भवन्ति यदा यदा एकस्य अभिजनः कुत्र अस्ति सृग्णः अस्ति सः इदानीं निवसति सः इदानीं तिष्ठति वसति पाटलिपुत्र इति चिन्तयतु परन्तु सः च पूर्विकाः कुतः आगताः सृग्णदेशात् आगताः तर्हि सोऽपि सौग्णः अर्थात् सद्य निवसति सः पाटलिपुत्रे परन्तु तस्य अभिजनः सृग्णः तर्हि सोऽपि सृग्णः कुरु इत्यर्थः यदा यदा अहम् इदानीं निवसामि नागपुरे मम मूलग्रामः अस्ति कोच्चि तर्हि अहं वस्तुतः मम अभिजनः कोच्चि मम निवासः नागपुरम् इति भेदः इति तस्य आशयः तर्हि अत्रापि अनादिप्रत्ययाः भवन्ति इति तर्हि उदाहरणं पश्यतु तत्र सृग्णः अभिजनः अस्य
शृघ्नः अभिजनः अस्य इत्यर्थे शृघ्नः अभिजनः अस्य इत्यर्थे शृघ्न शब्दात् अण् प्रत्ययः अनेन सूत्रेण भवति अभिजनश्च इति सूत्रेण अण् प्रत्यये यदा पूर्वम् अभिजनदेशवाचिनः इत्यर्थः अत्र अग्रे गच्छामः वयम् अग्रिमं सूत्रमस्ति आयुधजीविभ्यश्च पर्वते इति अग्रिमं सूत्रम् आयुधजीविभ्यः च पर्वते अभिजनार्थे अस्ति अत्रापि आयुधजीविनः इति भवन्ति आयुधजीविनः इत्युक्ते आयुधजीविनः इति शब्दस्य कः अर्थः भवति आयुधजीविनः नाम तत्र आयुधेन जीवनं कुर्वन्ति इत्युक्ते आयुधनिर्माणेन वा भवतु तादृश एवं प्रयोगः भवति आयुधजीविनः अभिधातुं प्रवृत्तेभ्यः इति तत्र अर्थात् तेषां जीवनं नाम तत्र आयुधनिर्माणं वा अथवा एकैकस्य आयुधेन ते जीवनं कुर्वन्ति तदेव आयुधजीवनम् इति तर्हि तस्य आशयः एवमस्ति पश्यतु तत्र सूत्रार्थं पश्यतु पर्वतवाचिनः प्रथमान्तात् अभिजनशब्दात् अस्य अभिजनशब्दात् अस्य इत्यर्थे च प्रत्ययः स्यात् तत्र नियमाः लक्षणानि कानि प्रत्ययः तु अभिधेयः अंशः च प्रत्ययः कस्मात् शब्दात् पर्वतवाचिनः अर्थात् पर्वतवाची शब्दात् परन्तु कदा पर्वतवाची शब्दात् भवति यस्य कस्यापि अभिजनः कस्यचित् पर्वतस्य नाम भवति तदेव अभिजनशब्दात् इति अर्थात् यदा कस्यचित् पूर्विकाः कस्मिंश्चित् पर्वते निवासं कृतवन्तः तर्हि तत्र किं किं निमित्तं पर्वतवाची अभिजन अनन्तरं पुनः किमस्ति तत्र पर्व आयुधजीविनाम् आयुधजीविनः ये भवन्ति ते अर्थात् आयुधेन ते जीवनं कुर्वन्ति ते तर्हि तत्र पश्यतु उदाहरणेन स्पष्टं भवति कृद्गोळः नाम पर्वतः एकस्य पर्वतस्य नाम अस्ति कृद्गोळः हृद्गोळः इति पर्वतः तत्र केचन पूर्विकाः यस्य निवसन्ति पूर्वमासीत् अभिजनः आसीत् ते आयुधजीविनः आसन् आयुधजीविनः इति आयुधेन ते जीवनं कुर्वन्ति स्म आयुधनिर्माणेन वा भवतु आयुधप्रयोगेण वा भवतु भिन्नप्रकारेण आयुधजीविनः इत्युच्यन्ते तर्हि तेषां यदि तस्मिन् विषये छप्रत्ययः भवति हृद्गोळः पर्वतः अभिजनः येषाम् आयुधजीविनां ते हृद्गोळीयाः इति आयुधजीविनः सन्ति कुत्रचित् अन्यस्मिन् प्रदेशे निवसन्ति परन्तु तेषाम् अभिजनः हृद्गोळपर्वतः हृद्गोळो नाम पर्वतः तत्र निवसन्ति स्म तेषां पूर्विकाः इदानीं नागपुरे एवं पश्यतु नागपुरे आर्डिनेन्स् फ्याक्टरी इति अस्ति तत्र आयुधनिर्माणं चलति ते सर्वे आयुधजीविनः तर्हि तेषाम् एकैकनिवासस्थानं भवति अभिजनस्थानं भवति तर्हि तथा पश्यतु तथा चिन्तयति अवगन्तुं शक्यते यद् आर्डिनेन्स् फ्याक्टरी मध्ये ये उद्योगं कुर्वन्ति ते सर्वे आयुधजीविनः ते आयुधानां निर्माणं कुर्वन्ति आयुधेन जीवन्ति तर्हि तेषाम् अभिजनः तेषाम् एकः पूर्वप्रदेशः भवति ते अत्र आगमनात् पूर्वं तेषां कश्चन प्रदेशः स्यात् सः प्रदेशः इति अर्थः तदेव पर्वतवाचिनः प्रथमान्तात् अभिजनशब्दात् अस्य इत्यर्थे च प्रत्ययः स्यात् पश्यतु भो यदि भाषायाः व्यवहारः नास्ति तर्हि एतादृशशब्दानाम् आवश्यकता एव नास्ति एतत् सर्वं लोकल् प्रयोगः अर्थात् बहु अत्यन्तसूक्ष्म
निरीक्षणम् अस्ति अत्र अन्यथा एतेषां सर्वेषां शब्दानां का आवश्यकता अस्ति प्रयोगः काव्यस्य कृते किम् एतादृशशब्दानां काव्ये कीदृशप्रयोगः भवति एतादृश एतस्य का आवश्यकता अस्ति तर्हि एतत् सर्वं सामान्यव्यवहारस्य उदाहरणानि एतानि सर्वाणि हृद्गोलः पर्वतः अभिजनः येषाम् आयुधजीविनां ते हृद्गोलीयाः हृद्गोलशब्दः हृद्गोलशब्दात् छ प्रत्ययः शस्त्रेण यस्य जीविका चलति सः आयुधजीव आयुधेन यस्य जीविका चलति स आयुधजीविका इति हृद्गोलशब्दः हृद्गोलशब्दात् किं भवति छ प्रत्ययः छ प्रत्ययस्य इय आदेशः छ प्रत्ययस्य इय आदेशः हृद्गोल इय यस्य इति चेत् अकारलोपे हृद्गोलीय इत्यर्थः आयुधजीविनः इति किमर्थम् उक्तम् यत्र सामान्यं पूर्विकाः निवसन्ति सामान्यजनानां तेषां तु अत्र बहुवचनमस्ति हृद्गोलीयाः हृद्गोलीयाः इति बहुवचने हृद्गोलीयाः तर्हि यथा पश्यतु ऋक्षोदः इति पर्वतः तत्र कस्यचित् अभिजनः अस्ति अर्थात् पूर्विकाः निवसन्ति येषां ते आर्क्षोदाः इति भवन्ति द्विजाः किमर्थं ते आयुधजीविनः न द्विजाः ते ब्राह्मणाः ते पूजादिकं पूजापाठादिकं कृत्वा जीवन्ति ते आयुधजीविनः न तेषां पूर्विकाः कुत्र आसीत् वृक्षोदो नाम पर्वते आसन् ततः ते अत्र आगतवन्तः द्विजाः सन्ति परन्तु किं नास्ति ते आयुधजीविनः न तत्र किं न भवति छप्रत्ययः न भवति तत्र तु सामान्यतः अण्प्रत्ययः भवति तत्र छप्रत्ययनिवारणाय ये आयुधजीविनः न सन्ति तेषां प्रयोगे छप्रत्ययः न भवेत् तदर्थं सूत्रे आयुधजीविनः इति शब्दस्य प्रयोगः कृतः तर्हि तत्र तस्य किमपि नास्ति वृक्षोदः नाम वृक्षोदः इति पर्वतः वृक्षोदशब्दात् अण्प्रत्ययः भवति चेत् आदिवृद्धिः भवति आदिवृद्धिः भवति चेत् ऋ इति आर् भवति आर्क्षोद इति रूपं भवति आर्क्षोद आर्क्षोदाः द्विजाः इति प्रत्युदाहरणम् आर्क्षोदाः द्विजाः इति प्रत्युदाहरणम् षण्डिकादिगणः अस्ति षण्डिकादिगणः षण्डिकादिगणपठितशब्देभ्यः षण्डिका सर्वसेन सर्वकेश शक शक षट रक शङ्क बोध इत्यादि षण्डिकादिगणः षण्डिकादिभ्यो ण्यः षण्डिकादिभ्यो ण्यः षण्डिकादिगणः अस्ति षण्डिकादिगणे ये शब्दाः षण्डिक सर्वसेन सर्वकेश शक षट रक शङ्ख बोध इति इत्यादि शब्दाः भवन्ति एतेभ्यः शब्देभ्यः अभिजन इत्यर्थे किं भवति ञप्रत्ययः भवति ञप्रत्ययः सः अभिजन इत्यर्थे षण्डिकादिगणपठितशब्देभ्यः प्रथमान्तेभ्यः ञप्रत्ययः स्यात् इति सूत्रार्थः किं भवति एतद् मिलित्वा करणीयम् अस्माभिः दृष्ट्वा किमस्ति सः अभिजनः इत्यर्थे सः अभिजनः इत्यर्थे प्रथमान्तेभ्यः षण्डिकादिभ्यः षण्डिकादिभ्यः ञप्रत्ययः भवति ञप्रत्ययः ञप्रत्ययः भवति इत्यर्थः षण्डिको अभिजनः अस्य इत्यर्थे षाण्डिक्यः षण्डिको अभिजनः अस्य इत्यर्थे षाण्डिक्यः इति रूपं भवति अर्थात् कस्यचित् पूर्विकस्य स्थानम् अस्ति अथवा सः ततः आगतः पूर्विकानां निवासस्थानं षण्डिक षण्डिक इति एकः प्रदेशस्य नाम अस्ति षण्डिक षण्डिकः
अभिजनः अस्य इत्यर्थे षण्डिक शब्दाद् ञ ञकारः इति या आदिवृद्धि षाण्डिक या यस्य इति चेत् अकारलोपः षाण्डिक या षाण्डिक्य षाण्डिक्य इति रूपं भवति षाण्डिकादिभ्यो न्यः इति इति एतदस्ति सिन्धुतक्षशिलादिभ्यो णौ इति अग्रिमं सूत्रं तद् वयम् इदानीं श्वः पश्यामः।